गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्री गुरवे नमः। गुरवे सर्वलोकानां भुजते भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। वागर्थाविव संवृद्धो वागर्थ प्रतिपत्तये जगतः पितरो वन्दे पार्वती परमेश्वरौ। अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। सर्वेभ्यः नमांसि भूयांसि। अस्माकं गणस्य नाम अघोरगणः। वयम् एकं नाटकम् अभिनयनं कुर्मः। नाटकस्य शीर्षकं गुरुभक्तिः। इदानीं यूयं सर्वे अस्माकं नाटकं पश्यन्तु। तस्यां पाठशालायां द्वौ छात्रौ स्तः। एकस्य छात्रस्य नाम सर्वेशः, अन्येकछात्रस्य नाम मुकुन्दः। सर्वेशः बहु उत्तमं पठति स्म। मुकुन्दः किञ्चित् किञ्चित् पठति स्म। सर्वेषात् अपेक्षया मुकुन्दः गुरोः निकटे भक्तिः अधिका अस्ति। सर्वेशः केवलं गुरोः निकटे सत्यतया नास्ति। तदा पाठशालायां किं कुरुतः इति द्रक्ष्यामः। हे छात्रौ, भोजनं खादितं वा? अस्तु, उपविश्य। हे छात्रौ, अत्र आगच्छतात्। कः मम अनुष्ठानपात्रं प्रक्षालितवान्? अहं भवतः अनुष्ठानपात्रम् अप्रक्षालनं। अस्तु, गच्छ। अस्तु, उपविश्य। अहो, त्वं पठितवान् वा? वद। उत्तमम्, उपविश्य। मुकुन्दः, त्वं न पठसि वा? अहं न पठामि। यतः त्वं न पठसि? अस्तु, श्वः वदतु। अस्तु, उपविश्य। चन्द्रार्धचूडशिखरे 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 प्रभवस्तनोति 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 गौरीस्तनोति तपयो जलधिं निपीय गौरीस्तनोति तपयो जलधिं निपीय गौरीस्तनोति तपयो जलधिं निपीय। प्रथमदिनं समाप्तः। द्वितीयदिने सर्वेशः किं करोषि इति द्रक्ष्यामः। हे छात्रौ, अत्र आगच्छतात्। अद्य कः मम अनुष्ठानपात्रं प्रक्षालितवान्? अहम् अप्रक्षालनं गुरु। गच्छ, पठ। गुरोः, ह्यः भवान् उक्तवान् वा तं श्लोकम् अहम् इदानीं इयं
वदामि। आमां ह्यः उक्तवान् खलु अस्तु वद। ॐ सदा बालरूपापि विघ्नाद्रिहन्ते महादन्ति वक्त्रापि पञ्चास्य मान्या विधीन्द्रादिमृत्या गणेशाभिधामे विधक्तां श्रियं कापि कल्याणमूर्तिः। उत्तमम्। इदानीं कथं वदसि? यः एक आवर्ति केवलम् अवदावत्, परन्तु अहमपि पञ्च आवर्ति अवदम्, अतः एतत् श्लोकम् अहं वदामि गुरु। परं शीघ्राय पठ। अस्तु। उपविश्य। न जानामि शब्दं न जानामि चार्थं न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यं न जानामि पद्यं न जानामि गद्यं चिदेकाशटास्य हृदि द्योतते मे चिदेकाक्षरास्य हृदि द्योतते मे मुखानि सरन्ते गिरश्चापि चित्रम् मुखानि सरन्ते गिरस्ता विचित्रम्। अस्तु पठ। इदानीम् एतत् श्लोकं लिखित्वा श्वः आगमिष्यावः। अस्तु। पठ। हे छात्रो पाठं प्रति उपविश्य। ओम श्री गुरुभ्यो नमः। हरिः ओम। वंदे विश्वाधिकं शांतं वन्दे विश्वाधिकं कान्तं अनादिनिधनं शिवम् अनादिनिधनं शिवम् निष्कलं क्षम्यतां गुरु, यतः अहं न लिखामि गुरु। यतः न लिखसि? गुरुः अहं लिखामि गुरुः। उत्तमं, बहु उत्तमम्। उपविश्य। त्वं न लिखसि? यतः तं श्लोकं 10 वारं लिखित्वा कक्ष्याः अन्तः आगच्छ। इदानीं बहिर्गच्छ। निष्कलं निष्कलङ्कं च शक्तिं ज्ञानक्रियात्मिकां पठ। हे सर्वेशः, त्वं तव पुस्तकं ददातु। किमर्थं? मया तं श्लोकं लिखितव्यः। अहं लिखामि, अहं न लिखामि। यतः सर्वेशः, गुरुः पृच्छतासि, त्वं किं वदासि? अहं जानामि, त्वं तव कार्यं कुरु। अस्तु। उपविश्य। मुकुन्दः, ह्यः अहम् उक्तवान् खलु, त्वं लिखसि वा? अहं लिखामि गुरु। वदातु। उपविश्य।
वन्दे विश्वाधिकं शान्तं वन्दे विश्वाधिकं शान्तं वन्दे विश्वाधिकं शान्तम् अनादिनिधनं शिवम् अनादिनिधनं शिवम् अनादिनिधनं शिवम् निष्कलं निष्कलङ्कं च निष्कलं निष्कलङ्कं च निष्कलं निष्कलङ्कं च शक्तिं ज्ञानक्रियात्मिकां शक्तिं ज्ञानक्रियात्मिका वन्दे विश्वाधिकं शान्तं वन्दे विश्वाधिकं शान्तं वन्दे विश्वाधिकं शान्तम् सर्वेषां किमर्थं निद्रां करोषि क्षम्यतां करो न न यतः ह्यः रात्रिः अहं पादोन एकवादने गुरु किमर्थम् अहम् आगमपाठम् अपठन् गुरु अस्तु त्वं निद्रां करोषि वा अतः ठोकतु अस्तु गुरु अहं बहिर्गत्वा आगच्छामि हे सर्वेशः ठोकतु अहं जानामि वन्दे विश्वाधिकं शान्तं अनादिनिधनं शिवं निष्कलं निष्कलङ्कं च मुकुन्दः उपविशतु अहं बहिर्गत्वा आगच्छं खलु तदा त्वं किम् अकरोः अहम् अठोकं गुरु तथा वा आं गुरु त्वम् अठोकः आं गुरु मुकुन्दः उत्तिष्ठतु त्वं वद एषः किम् अकरोत् एषः सत्यं वद एषः उपविशति स्म गुरु क्षम्यतां गुरु अहम् उपविशन् एतद्विषये शेषमपि त्वं सत्यतया नास्ति अतः परं किं किं विषये त्वं सत्यतया आसीः इति अहं न जानामि क्षम्यतां गुरु यः वन्दे विश्वाधिकं श्लोकम् इति लिखसि वा आं गुरु तव पुस्तकं ददातु गुरु ददातु क्षम्यतां गुरु अहं न लिखामि त्वं सदा सत्यतया नास्ति सर्वेषः एतद्विषयं च असत्यं यतः सर्वेषः त्वम् असत्यं जल्पन् आसीः त्वं गुरोः निकटे सत्यतया भवितव्यः इतः परं त्वं सत्यतया यदि गुरोः निकटे सत्यं च भक्ति च परन्तु शीलं च आसीः त्वं बहु बुद्धिमते भविष्यसि पाठं केवलं त्वं बहु बुद्धिमते न भविष्यसि अस्तु वा महोदय उपविश्य तौ पाठशालां सम्पूर्णतया पठित्वा गतवन्तौ तत्समये एका स्पर्धा आगच्छति तस्यां स्पर्धायां द्वौ छात्रौ किं कुरुतः इति द्रक्ष्यामः क्रिं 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 नमस्कारः गुरु मुकुन्दः सम्यक् अस्ति वा भवान् आशिषा अहं सम्यक् अस्ति गुरु अस्मि गुरु आशिष मुकुन्दः एका स्पर्धा आगमिष्यति त्वं निश्चयमेव स्पर्धा प्रति गच्छ अस्तु गुरु परम् अहं कथं स्पर्धायाः गमिष्यामि यतः त्वं न गच्छामि इति वद मे बहुपाठं न जानामि गुरु किञ्चित् पाठमेव अहं जानामि त्वं स्पर्धा प्रति गन्तव्यः त्वं योग्यः अस्तु गुरु अहं गच्छामि
हे मोहन्दः, अत्र त्वं किं करोषि? अहं स्पर्धार्थम् आगच्छामि। त्वं पाठशालायां पाठं न अपठः किल, अत्र किं करोषि? आम्, अहं पाठं सम्यक् न अपठम्। मम गुरोः वाक्यं शृणोमि। अहं स्पर्धार्थम् आगच्छामि। अस्तु, तस्यां स्पर्धायाम् अहं केवलं जेष्यामि, त्वं पश्य। अस्तु, गच्छ। आम्, त्वं पाठशालायां सम्यक् अपठः इति अहम् आशयोमि। अहं पाठशालायां सम्यक् अपठम्। आपो वा इदगुं सर्वं विश्वा भूतान्यापः प्राणा वा आपः पशव आप नमापो मृदमाप सम्र मृदमाप सम्र आगमनामनि श्लोकं वद। कामिकं योगजञ्चिन्त्यं कारणं मजितं तथा दीप्तं सूक्ष्मं सहस्रं च अंशुमानुसप्रभेदकं विजयं चैव निःश्वासं स्वायम्भु सप्रतसभा मे गोपाय यथसभ्या आसभासतः तानिन्द्रियावदः कुरु सर्वमायुरुपासताम् अहे अये सुब्रह्मण्यभुजङ्गस्तोत्रे प्रथम श्लोकं वद। सदा बालरूपापि विघ्नात्रयन्ति महादन्तिवक्त्रापि पञ्चास्यमान्या विधीन्द्र सन्नो वातः पवता माधरिष्वा सन्नस्तु पदसूर्यः अहानिशं भवन्तु नस्तगुं रात्रिः प्रतिधीयतां समुसानो विच्चतु समादित्य उदयतु नः शिवानसन् शब्दं वद। नकारान्तः पुल्लिङ्गः सुन्सप्तः स्वा आम्, अहं मुकुन्दः। ॐ आपो वा इदगुं सर्वं विश्वा भूतान्यापः प्राणा वा आपः पशव आपो नमापो मृतमापः सम्राडापो विराडापः स्वराडापश्छन्दागिष्यापो ज्योतिगिष्यापो यजुगिष्यापः सत्यमापः सर्वा देवता आपो भूर्भुवः सुवरापो ॐ श्वन् शब्दं वद। नकारान्तः पुल्लिङ्गः श्वन् शब्दः स्वाहा श्वानो श्वानः श्वानं श्वानो शुनः शुनाश्वभ्यां श्वभिः शुनेश्वभ्यां श्वभ्यः शुनः श्वभ्यां शुभ्यः शुनः शुनोः शुनां शुनि शुनोः श्वसु हेष्वन् हेष्वानो हेष्वानः। ॐ सप्रथसभां मे गोपाय ये च सभ्याः सभासदः तानिन्द्रियावतः कुरु सर्वमायुरुपासताम् अहेर्बुद्धिमन्त्रं मे गोपाय यमृषयस्त्रैविदा विदुः ऋचः सामान्ययजुगुंषि साहि श्रीरमृता सताम्। सुब्रह्मण्यभुजङ्गस्तोत्रे प्रथम श्लोकं वद। ॐ सदा बालरूपापि विघ्नाद्रिहन्त्रे महादन्तिवक्त्रापि पञ्चास्यमान्या विधीन्द्रादिमृग्या गणेशाभिधामे विधक्तां श्रियं कापि कल्याणमूर्तिः। धन्यवादः। सम्यक् गच्छ। धन्यवादः। श्रद्धायां मुकुन्दः जयम्।
यस्य उत्तरम् अवदः गुरोः आशिषा अहं जयामि। अहं दोषेण उक्तवान् नमस्ते अहमपि गुरोः निकटे भक्तिं प्रदर्शयामि भक्तिमाचरन् भवामि सर्वं गुरोः आशिषा कृपा। कुर्यान्ततो लब्धज्ञानं शिवागमनये शब्दादिशास्त्रेषु च नित्याचारसुबालकं बुधवरं छात्रप्रियं बोधकं सुब्रह्मण्यशिवध्वजं मम गुरुं स्वस्ते भजे सादरम्। धन्यवादः नमस्कारः। भैरवः प्रथमशिष्यः सर्वेशः द्वितीयशिष्यः मुकुन्दः नमस्कारः। वेदाध्यापकः सेल्वेलायुधः आगमाध्यापकः विघ्नेशः अन्येक अध्यापकः कार्तिकशङ्करः। वयं कथां सर्वे लिखामः।